प्रसन्नाङ्गरागं प्रभाकाञ्चनाङ्गं काञ्चनाङ्गं जगद्भीतिशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं भजे पावनं भावना नित्यवासं भजे बालभानुप्रभाचारुभासम् भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामेति सम्प्राप्तरक्षम् कृताभीलनादं क्षितक्षिप्तपादं घनक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्वाप्तकेशं भुजाश्लेषिताश्मं जय श्रीसमेतं भजे रामदूतं चलद्वालघातं भ्रमश्चक्रवाणम् कठोराट्टहासंप्रभिन्ना जजाण्डं महासिंहनादाद्विशीर्ण त्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायम् रणे भीषणे मेघनाथे सनाथे सरोषे समारोपिते मित्रमुख्ये कघानां घनानां सुराणां च मार्गे नटन्तं वहन्तं महनुमन्तमीडे कनद्रत्नजम्भारिदम्भोलिधारं कनद्दन्तनिर्धूतकालोग्रदन्तं पदाघातभीताब्धिभूताधिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षं महाग्राहपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां महात्याशु ते पादपद्मानुरक्तो नमस्ते कपि श्रेष्ठरामप्रियो यः सुधाुमुल्लङ्घ्यनाथोऽग्रदीप्तः सुधाचौषधिस्थाः प्रगुप्तप्रभावः क्षणद्रोणशैलस्य सारेण सेतुं विनाभूः स्वयं कः समर्थः कपीन्द्रः निरातङ्कमाविश्य लङ्कां विशङ्को भवानेव सीतातिशोकापहारी समुद्रान्तरङ्गादि रौद्रं विनिद्रं विलङ्घ्यो रुजङ्घस्तुतामत्यसङ्गः रमानात रामः क्षमानात रामः अशोकेन शोकं विहाय प्रहर्षम् वनान्तर्गनं जीवनं दानवानं विपाट्यप्रहर्षात् हनुमान् त्वमेव जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्री हनुमत्प्रभो मे दयालु महायोगिनो ब्रह्मरुद्रादयो वा न जायान्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीदप्रभो वा नरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभृत्या सूर्याय तुभ्यं नमस्ते कृतामत्यकार्याय तुभ्यम् नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजङ्गप्रयातं प्रभाते प्रदोशे वाचा दरात्रेऽपि मत्यः पठन्नश्नतोऽपि प्रमुखागजालः सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति इति श्री आदिशङ्कराचार्यविरचिता श्रीमद् आञ्जनेयभुजङ्गप्रयातस्तोत्रं सम्पूर्णम्